प्रलय साधन शक्तिरेका छाये वयस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा तदि विकार विशेषयोगा संजायते न हि कथं पृथगस्ति हेतोः यशम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाखिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तावृतेव हि च विष्णुतयापि भाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले वदति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णोर्महात्सैहयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्मान्यथाश्मशकलेषु निजेषु तेजः स्वीयं कियत्प्रकटयत्यपि तत्र ब्रह्मायणेश जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं निधाय कुम्भा वन्दे प्रणामसमये स गणाधिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीगगनमम्बुमरुद्दिशश्च कालस्तदात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशक्तियं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया भ्रमति सम्प्रदतालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिचयश्रुतयस्तपांसि ब्रह्मादिगीतपदगामदयश्च जीवाः यद्दत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमतवेन्द्रमहोत्स्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयादिमेति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्यतस्य सदृशीं तनुवापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ताकान्तः परमपुरुषः कल्पतरवो द्रुमा भूमिश्चिन्तामणिगणमयी दोयममृतं कथागानं नाट्यं गमनमपि वंशीप्रियसखी चिदानन्दं ज्योतिः परमपीतनास्वाद्यमपि च स यत्र क्षीराब्धि स्रवति सुरभिभ्यश्च सुमहान् निमेषार्धाख्यो वा ददति नदी यत्रापि समयः वजेष्वेतद्दीपं तमहमिहालोकमिति यं विदन्तस्ते सन्तक्षिति विरलचारा कतिपये ईश्वरः परमः कृष्णं श्री रत्नाकरं प्रणयते कलाविलासं श्यामं त्रिवङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति कान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं
कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिन्यविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं शापसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णः स्वयं समभवत्पालकुमार्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभाप्रभवतो जगदण्डकोटि कोटिस्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायागियस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदविधायमाना सत्त्वाबलं विपरसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मकया परस्यो यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायुतेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि जगाम्नि तले च तस्य देवी महेश हरिनामसुतेषु तेषु ते ते प्रभावनिचया विहिताश्रयेण गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका छाये वयस्य भुवनानि विभक्तिदुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा तदिविकारविशेषयोगा सञ्जायते न हि ततः हेतोः यः शम्भुतामपि तथा समुपैति कार्या गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिदेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तावृदेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यत्कारणान्नवदले भजति स्म योगा निद्रामनन्तजगदण्डसरोमधूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णोर्महांसरिहर्यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्मागताश्रुशकलेषु निजेषु तेजः स्वीयं कियत्प्रकटयत्यपि तत्र ब्रह्मायणेष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमये स गणाधिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीगगनमम्बुमरुद्दिशश्च कालस्तदात्ममनसीति जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः
यस्याज्ञयानमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोपकामनिजयश्रुतयस्तमासि नजर उनका बहुत नजर लगा दो सबके नजर उतारे वाला खुद हाथी हाँ